सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा। नमो नमः। गतासु कक्षासु अस्माभिः कारकप्रकरणस्य अभ्यासः विहितः। तत्र प्रथमा विभक्तिः, द्वितीया विभक्तिः कर्मकारकं, तृतीया विभक्तिः करणकारकं, चतुर्थी विभक्तिः संप्रदानं, पंचमी विभक्तिः अपादानम् इति एतेषां विभक्तीनां तथा च कारकाणाम् अभ्यासः अस्माभिः कृतः। अधुना नवमे पाठे षष्ठी विभक्तिः, सप्तमी नाम अधिकरणकारकं, तथा च संबोधन विषय तथा किंचित अधिकं नास्ति किन्तु अस्ति सिलेबस मध्ये इति कृत्वा पठामः। शेयर करोमि। षष्ठी विभक्तिः। षष्ठी विभक्तेः उपयोगः कुत्र कुत्र इति चेत् स्वस्वामिभावसम्बन्धार्थे यत्र कुत्रापि सम्बन्धः दर्श्यते, सम्बन्धं दर्शयितुं षष्ठी विभक्तेः उपयोगः। उदाहरणार्थम् एतत् मम पुस्तकम् अस्ति। पुस्तकमध्ये मम मध्ये तत्र सम्बन्धः स्वस्वामिभावसम्बन्ध। तथैव तत् तस्य पितुः गृहम् अस्ति। पितुः गृहम् इति गृहं तथा पितुः उभययोः तत्र सम्बन्धः वर्तते। एतत् तव कारयानं, रामस्य भार्या, मुकुन्दस्य अम्बा, अम्बायाः जननी इत्यादिकं सर्वं सम्बन्धं दर्शयितुं षष्ठीविभक्तेः उपयोगः। ततः केचन शब्दाः सन्ति। उदाहरणार्थम् उपरि, अधः, उत्तरतः, दक्षिणतः इत्यादिकं, पुरतः, अग्रतः, पृष्ठतः, दक्षिणतः, वामतः, कृते इत्यादीनां शब्दानां योगे पुनश्च षष्ठी विभक्तेः उपयोगः भवति। उदाहरणार्थं गृहस्य उपरि काकः तिष्ठति अथवा उपविशति इति। उपरि शब्दस्य योगे गृह इति शब्दस्य षष्ठी विभक्तिः, पुरतः अथवा अग्रे इति शब्दस्य योगे षष्ठी विभक्तिः उपयोजनीया। उदाहरणार्थं मन्दिरस्य पुरतः अथवा मन्दिरस्य अग्रे तत्र वाटिका अस्ति इति। तस्य पृष्ठतः जलाशयः अस्ति। मन्दिरस्य पृष्ठतः अथवा तस्य पृष्ठतः जलाशयः अस्ति। विद्यालयस्य दक्षिणतः क्रीडाङ्गणम् अस्ति। दक्षिणतः, वामतः इति। भूम्याः अधः जलमस्ति इति ज्ञातव्यम्। एवमेव ततः अग्रिमः कर्मणि षष्ठी इति अपि एकः प्रसिद्धः प्रयोगः वर्तते। नाम विभज्य प्रयोगः इति पूर्वं मया पाठितम् आसीत्। उदाहरणार्थमस्ति पिता धनं गणयति इति सरलं वाक्यं। पिता धनं गणयति, तत्र कर्मपदं किं? धनम् इति कर्मपदम्। तस्य कर्मपदस्य षष्ठी विभक्ति करणीया। तदा यदा क्रियापदस्य विभज्य प्रयोगः क्रियते, उदाहरणार्थं किं? पिता गणयति, गणनां करोति इति यदि वदामः चेत् कर्मपदस्य षष्ठी करणीया। पिता धनस्य गणनां करोति इति। धनं गणयति, धनमिति कर्मपदमासीत्, तस्य षष्ठी कृत्वा गणनां करोति इति क्रियापदस्य विभज्य प्रयोगः। तथैव अहं चायं न पिबामि। पिबामि इत्यस्य किं कुर्मः? पानं न करोमि चेत् अहं चायस्य पानं न करोमि इति। लेखकः पुस्तकं लिखति, लेखकः पुस्तकस्य लेखनं करोति, सः कथां शृणोति, सः कथायाः श्रवणं करोति। भक्तः देवं पश्यति, भक्तः देवस्य दर्शनं करोति इत्यादिकम्। विभज्य प्रयोगस्य एवमेव सर्वं ज्ञातव्यम्। प्रक्षालयति प्रक्षालनं, पूजयति पूजनं करोति, ताडयति ताडनं करोति, कर्तयति कर्तनं करोति इत्यादिकम्। इति षष्ठी विभक्तिः अत्र समाप्यते। ततः पूर्वं कुर्मः षष्ठी विभक्तेः। कुत्र कुत्र सम्बन्ध, यत्र सम्बन्धः रिलेशन् वर्तते तत्र षष्ठी विभक्तेः उपयोगः। दशरथस्य पुत्रः रामः इति।
ततः पुरतः पृष्ठतः दक्षिणतः वामतः इत्यादीनां शब्दानां योगे अपि तत्र षष्ठी उपयुज्यते। मन्दिरस्य पुरतः, मन्दिरस्य पृष्ठतः, उपरि, अधः, दक्षिणतः, वामतः, अग्रे, स्य कृते, रामस्य कृते, कृते इति शब्दानां योगे अपि षष्ठी विभक्ति भवति, कर्मणि षष्ठी। एतत् सरलं षष्ठी विभक्तेः अधिकः अभ्यासः अथवा अधिकः विस्तारः नास्ति। ततः वर्तते षष्ठी विभक्ति, सप्तमी विभक्ति। सप्तमी विभक्तेः उपयोगः अत्र लोकस् नाम अधिकरणं दर्शयितुं भवति। अधिकरणे सप्तमी, अधिकरणं द्योतयितुं सप्तमी विभक्तेः उपयोगः। उदाहरणार्थं ग्रामीणाः ग्रामे निवसन्ति, जनाः ग्रामे निवसन्ति। निवासः इत्यस्य लोकस् किम् इति चेत् ग्राम इति कृत्वा तत्र अधिकरणे सप्तमी विभक्ति क्रियते। माता स्वयंपाकगृहे भोजनं पचति। वृक्षे बहूनि फलानि सन्ति। वृक्ष इति स्वयंपाकगृहम् इति आधारः। कपाले तिलकं धरामि। शिक्षकः कृष्णफलके तिष्ठति इत्यादिकम्। आधारः त्रिधा औपश्लेषिक सप्तमी, एतत् सर्वम् अस्माभिः पठितम् आसीत् पूर्वमेव कारकप्रकरणे इति कृत्वा वस्तुनः सम्बन्धः यत्र भवति तत् संयोगम् एकदेशेन सह सम्बन्धं द्योतयितुम् औपश्लेषिक सप्तमी उपयुज्यते। उदाहरणार्थं बालाः आसने उपविशन्ति, नाम आसनस्य एकस्मिन् भागे एव उपविशन्ति। तत्र उभययोः वस्तुनः तथा आसनस्य एकदेशसंयोगः वर्तते इति कृत्वा तत्र औपश्लेषिकसप्तमी। माता पात्रे ओदनं पचति इति अपरम् उदाहरणम्। अहम् आसन्दे उपविशामि, पुनः मम च आसन्दश्च, आसन्दः अनयोः वस्तुनः संयोगः वर्तते इति कृत्वा तत्संयोगं दर्शयितुं सप्तमी विभक्तिः। वैषयिक सप्तमी विषय विषयी संबंधः अथवा भावः द्योतयितुं तत्र पुनः वैषयिक सप्तमी उपयुज्यते। प्रेम, आसक्ति, अनुरागः आदरसूचकानां शब्दानां योगे अपि सप्तमी भवति। उदाहरणार्थं मम मोक्षे इच्छा अस्ति। मोक्षे इति मोक्षविषयकी इच्छा इति कृत्वा वैषयिक सप्तमी। अस्माकं ईश्वरे भक्तिः अस्ति। अधिष्ठान नाम अधिकरणं किम्? ईश्वरः। भक्तेः अधिकरणं वर्तते ईश्वरः इति कृत्वा ईश्वरे इति सप्तमी। तव संस्कृते रुचिः अस्ति वा? संस्कृत इति विषयः रुचेः विषयः भवति इति कृत्वा तत्र सप्तमी। नचिकेता परमपुरुषार्थे रतः। तस्य रतिः अथवा रतेः विषयः कः इति चेत् परमः पुरुषार्थः। अभिव्यापक सप्तमी नाम सर्वदेशेषु व्याप्तं यद् भवति तद् द्योतयितुम् अभिव्यापक सप्तमी उपयुज्यते। सकल अवयवे अथवा सकल अवयव व्याप्ते पदार्थे सप्तमी। उदाहरणार्थं किं? तिलेषु तैलं भवति। The oil is there in the all parts of Sicily Sea. तो तिलेषु तैलम्। सर्वशरीरेषु आत्मा अस्ति इति नास्ति। एकस्मिन् अवयवे हृदये एव आत्मा अस्ति इति नास्ति। आत्मा तु सर्वशरीरं व्याप्तम् अस्ति इति सिद्धान्तः। शरीरे प्राणाः न भवन्ति चेत् भवन्ति चेत् सः जीवितः, नो चेत् मृतः इति उच्यते। शरीरे प्राणाः, शरीर इति प्राणानाम् अत्र आधारः इति कृत्वा शरीरे इति सप्तमी। शर्करायां माधुर्यं भवति। शर्करा नाम शुगर। शुगर मध्ये माधुर्यम् एकस्मिन् अवयवे भवति, एकस्मिन् अवयवे न भवति इति नास्ति। सकल अवयवे व्याप्तं भवति माधुर्यम्। समुद्रे लवणता भवति सर्वत्र एव। सर्वे एव समुद्राः लवणयुक्ताः इति कृत्वा समुद्रे इति। समयसूचकः यदि शब्दः उपयुज्यते, प्रातःकालः, मध्याह्नः, तद् द्योतयितुं कालः द्योतयितुं पुनः सप्तमी विभक्ति। अहं 5 वादने उत्तिष्ठामि, अग्रिमे मासे तव जन्मदिनमस्ति। ते रात्रौ रात्रि
इति समयसूचकः शब्दः इति कृत्वा पुनः तत्र रात्रौ भोजनं न कुर्वन्ति रात्रौ इति सप्तमी भवति। समयवाचक कोऽपि शब्दः भवेत् एतेषु सप्तमी विभक्ति तस्य योगे उपयुज्यते। यस्मिन् कौशल्यं वर्तते कुशलता वर्तते एक्स्पर्टी तत्रापि तत् एक्स्पर्टी द्योतयितुं सप्तमी विभक्ति। अर्जुनः धनुर्विद्यायां सा विद्या तत्र सप्तमी विभक्ति क्रियते। माता पितृ पालने अथवा पुत्र लालने कुशला इत्यादिकं सर्वं बहुभिः ज्ञातुं शक्यते। अग्रिम संलग्नः व्यग्रः व्यापृतः लग्नः युक्तः तत्परः इत्यादीनां शब्दानां योगे अपि सप्तमी विभक्ति। उदाहरणार्थं गृहकार्ये लग्नः आसीत् सः अथवा सा गृहकार्ये लग्ना आसीत् गृहकार्ये इति। अद्य अहं गृहस्वच्छता कार्यकर्मणि व्यापृतः आसम्। टुडे I was engaged in cleaning house. So बालस्तावत् क्रीडायां लग्नः इत्यादिकं सर्वम् अत्र उपयोक्तुं शक्यते। क्रियापदैः सह पुनः सप्तमी विभक्ति उपयोक्तुं शक्यते। उदाहरणार्थं पतति इत्यादीनां योगे सप्तमी विभक्ति कर्तुं शक्यते। बालः कुत्र पतति कुत्र इति प्रश्नः आयाति चेत् कूपे पतति क्रीडाङ्गणे पतति इति कृत्वा पतति इत्यस्य योगे अपि सप्तमी विभक्ति उपयोक्तुं शक्यते। स्थापयति established, so he puts, he places what aham chittam ishvare sthapayami, so the place is ishvara. The chittam sthapayitum tatra आधारः कः ईश्वरः इति कृत्वा ईश्वरे इति सप्तमी। उत्पीठिकायां पुस्तकानि स्थापयामि इत्यादिकम्। क्षिपति मुञ्चति अस्यति इत्यादीनां योगे अपि सप्तमी विभक्ति उपयोक्तुं शक्यते। बालकाः नद्यां पाषाणखण्डान् क्षिपन्ति इति अन्यदपि उदाहरणं वर्तते। प्रेषयति अहं गृहे पत्रं प्रेषयामि अथवा अहं कार्यालये सन्देशान् प्रेषयामि इत्यादिकं। प्रविशति इत्यादिकानि क्रियापदानि अत्र सन्ति। प्रविशति मंदिरे प्रविशति मंदिरं प्रविशति उभयथा उपयोक्तुं शक्यते। समरी अधिकरणे सप्तमी विभक्ति उपयुज्यते। औपश्लेषिक सप्तमी तस्यैव अधिकरणस्यैव प्रकारः। अधिकरणे इति उच्यते चेत् एतत् सर्वं तत्र कवर् भवति। औपश्लेषिक सप्तमी वैषयिक सप्तमी अभिव्यापक सप्तमी। समयवाचक शब्दस्य योगे अपि सप्तमी विभक्ति उपयुज्यते। कौशल्यता अथवा कुशलता अथवा कौशल्यं यत्र कुत्रापि वर्तते तत्र सप्तमी विभक्ति उपयुज्यते। संलग्न व्यापृत व्यक्त संलग्न व्याप्तं व्यापृतम् इत्यादीनां शब्दानां योगे अपि तत्र सप्तमी। तत्र कानिचन क्रियापदानि अपि सन्ति। स्नीयति क्षिपति इत्यादिकं सर्वं तेषां योगे सति सप्तमी अपि अस्माभिः अधीता आसीत् यदा वयं कारकप्रकरणं पठितवन्तः। रामे वने गते सति दशरथः मृतः। रामे वने गते रामे वनं गते सति इति आसीत्। रामे वनं गते सति दशरथः मृतः। रामे इति सप्तमी गते सति इति अपि सप्तमी आसीत्। अस्तु अधुना एतद् अनुगुणम् एतद् आधारेण वयम् अस्य पुस्तकस्य नवमं पाठं प्रति गच्छामः। नवमः पाठः वर्तते 9th लेसन। जेनेटिव संबंधवाचक लोकेटिव अधिकरण वोकेटिव संबोधन एतेषां विभक्तीनाम् अत्र मुख्यत्वेन उपयोगः भवति। तत्र अकारान्त एवं भवन्ति। स्य ओस् नाम रामस्य रामयोः रामाणाम् एवं भवति। लोकेटिव सप्तमी विभक्तेः इ ओस् शु राम प्लस इ इट बिकम्स रामे रामयोः रामेषु इत्यादिकं। न्यूटर जेंडर एज द सेम मस्कुलिन लाइक वनस्य वनयोः वनानां वने वनयोः वनेषु। The preceding short vowel becomes long before adding nam pratyaya. Ram, nam.
Rama Nam. It was a Rama Shabda Akaranta that no changes into Rama. So Rama Nam becomes. Hmm? The family is A before H and Shu. So Rama is change it, it will become Ramayoho. Hmm? Hmm? Rameshu. Hmm. What happens that akara changes into ekara plus okara there would be ayadi sandhi. Then this is how we get the form Rama Yoho. Yakara comes in between, right? So it becomes A changes into A and it becomes Rama Yoho. Similarly, Rameshu, there is no any another sandhi because Sh is there. So similarly, the preceding short vowel that we did. The next is ikaranta noun like a Hari. The vibhakti pratyas are as, os, am, nam. There is some typo again. It should be nam. Au, os, shu. So directly we can use harehe, hariyoho, harinam, harau, hariyoho, harishu. This is how directly memorize the words. The vocative singular of noun ending in a is the same as the prelude, and that of nouns ending in e is formed by simply changing e into a. The dual and the plural of the vocative are in all cases the same as those of the corresponding noun. So basically what they are saying, the Prathama Vibhakti and Sambodhan Vibhakti will be same. Only singular form will change. For example, Prathama Vibhakti was Ramaha, Ramau, Ramaha. In Sambodhan there will be Rama, Ramau, Rama. That's it. Similarly, Saptami Vibhakti of Hari Shabda it was Hare, Hari, हरयः प्रथम विभक्ति was हरिः हरि हरयः. That was prathama vibhakti. Sambodhanam prathama vibhakti ekvachanam will change, it will become he hare. Then rest of the part would be he hari he harayah. That's it. Now there are few more regarding vari shabda. Similarly, varinah, varinoho, varinam, varini, varinoho, varishu. He vare, he vari, he varini, he varini. Just memorize the words that will help you. अवकाशः स्पेस रूम आचारः कंडक्ट खड्गः अस्वॉर्ड ग्रीष्मः समर चंद्रः द मून दीपः अ लैम्प धनपतिः गॉड ऑफ वेल्थ वगैरह धनिकः रिच मैन धर्मः ड्यूटी वर्च्यू निधिः स्टोर पराक्रमः एक्सप्लॉइट पालकः प्रोटेक्टर प्रकाशः लाइट प्रसादः फेवर और ग्रेस यक्षः सर्वेंट ऑफ कुबेर वर्णः कलर कलर कास्ट वासः रेसिडेंस वीरः वॉरियर वृषः बुलक श्वापदः अबीस्ट ऑफ प्रे सुमंत्रः नेम ऑफ रामस चैरिटियर. Intergender nouns are there. औषधम medicine, कारणम cause, घृतम it should be घृतम, घृतम घी, चरितम the manner of living life, चित्तम mind, प्रयाणम evidence or the authority. It should be pramanam, not prayanam. Pramanam. Yuddham battle, youtham head, langulam tail, vachanam saying, valuram immunity, saundaryam beauty, hermium mansion, and himam snow. Adjectives are there. Allahadakaha va, Allahadaka va, Allahadakam. Any of these we can use. Garhyam censurable, चंडम अथवा चंड हॉट दीर्घम दीर्घ दीर्घा लॉन्ग प्रथम प्रथम फर्स्ट प्रशस्यम प्रशस्य इत्यादिकम देशभक्ति लवणम साल्ट श्रेष्ठम अथवा श्रेष्ठ बेस्ट सुपीरियर. नाउ two more dhatus are introduced. Shama, Kshamati, sorry,
fourth conjugation, so it would be kshamyati, to forgive, to pardon. Ruha dhatu we have already seen, which means grow. Prarohati also means the same. Prarohati means to grow. Upavishati means to sit. And kwa means where. I think we had done this again. Now we'll go with sentences. Fast, you have to do 20 minutes only. We have. नराणां पालको नृपः. Who will go first? The king is the protector of the people. The king is protector of people. Okay. Palakah, protector. Fine. Next, samudrasya jalam lavanam. The water of the sea is salty. The water of the sea is salty. Devasya prasadena jivami. Prasadena. I live with the help of or due to the favor of God or due to God's favor. Due to God's favor or due to God's grace, I live. Astanam tatvam prajno bodhati. Excuse me, I write it down. I live by the grace of God. Yeah, that is also fine. I live by the grace of God. Shastranam tatvam prajno bodhati. Prajnaha Shastranam Tatvam Bodhati. The wise man teaches the essence of Shastras. Bodhati. Bodhati means teaches, to understand. To understand? Yeah. In first, we saw that word, na, bodhati. Understand. So the prajna, the wise man, understands or knows the truth of Shastras. Virayor yuddham bhavati. Virayah yuddham bhavati. The war happens. There is fight between two warriors. There is a fight. Fight means yuddham. Fight between two warriors. Fight. Okay. Yeah. That way also, Shashti also we can use, Saptami also. Both way we can use. The war happens between two warriors. We can say that also. The fight is happening in two warriors. The war of two warriors is happening. That way also we can say. The ocean is a store of water. Asaneshu upavishanti. Asaneshu upavishanti. They sit on the seats. Asaneshu upavishanti. Tatra dirghadesha sandhi happened and it became asaneshu upavishanti. Girehi shikarad vrishah patati. A bullock falls from the top of the mountain. Yes. Kasare kamalan bhavanti. Lotuses emerge in the lake. Kasare kamalani udbhavanti iti. Gajanam yutham charati. The herd of elephants move. Yes. Grishme suryasya prakashashchando bhavati. In summer, sunlight is hot. Yeah. Varnanam brahmana sreshtha. Brahmanas are superior among all classes or castes. Brahmana is singular. Vrishinam vachanam pramanam. The words of the rishis are proof. Or the authority. Praman. Shathanam charitram garhyam.
The manner of the leading life by rogue is censorable. Yes. कवयोः कवयो नीतिषु वीराणां पराक्रमान् कथयन्ति. Poets publish the exploits of warriors in the world or among people. Prathayati to spread to. Yes. Hare pustakam kwasti. That should be question mark actually. Hey Hare, where is the book? Hey Hari, where is the book? Hey Hari, where is the book? While translating into English, we have to say Hari only. Hey Hari. In Sanskrit, it would be Hey Hare. In English, Hey Hari. Oh Hari. Nagare jana vasanti. You are in unmute, I think. Nandini ji is going, right? Yeah. People dwell in the town. Well, they stay in town. Yeah. Ramasya putra gramam gachanti. Rama's sons go to the village. Vanishu shwapadaha santi. Bees are in the forest. Acharya shishyanam dharmam kathayanti. The tutor tell the duty to the pupils. Shishyanam dharmam. Their pupils' duties, responsibilities. Okay. Manushanam agadena vyadhayo nashyanti. People's diseases are destroyed by medicine. So manushanam vyadayah agadena nashyanti. Ramasya sarathihi sumantro vanam ratham nayati. Sarathi Sumantraha Ramasya Ratham Vanam Nayati. और बोथ वे रामस्य सारथिहि सुमंत्रः रथम वनम नयति और वनम रथ whatever द्विकर्मक धातु is this नयति so double कर्म तो द्वितीया कर्म कारकम रथम also कर्म कारकम. चंद्रस्य प्रकाशो जनानाम् आह्लादको भवति. चंद्रस्य the moonlighting lights the moonlight delighting the people. Yeah, the chandrasya prakasha, the light of moon is alhadaka. Alhadaka. Like delighting. Here there was some word na alhadaka, delighting. Okay, yeah. Yeah, delighting. Delighting for people. Girishu vasanti simhaha. Lions dwell in forests. Arinam sainikan nrupatir jayati. And Nrupatihi Arinam Sainikan Jayati. The king wins the sainya of the enemies. Yodhasya panu khadgosti. The sword in the two hands of warrior. Two hands. Pani is the word. So adhikaran we have to make it is singular. Pani iti shabdah saptami vibhakti would be panu. Hari harau similarly. Yodhasya panu. Now in one hand only, not two hands. Yodhasya panu khadgosti. The sword is there in the hand of Yodha, warrior. Dhurjatau yatinam chittam asti. Ascetic's mind is in Shiva. Okay, English one now. The conduct of two sons of Hari is praiseworthy. Harehe Putrayoho Acharam
या अस्ति अर्हति आचारः प्रशस्यः अस्ति. अस्ति. There are lamps in the houses. गृहेषु दीपाः सन्ति. गृहेषु दीपाः सन्ति. The yakshas are the servant of the god of wealth. यक्षाः धनपतेः किङ्कराः सन्ति. Nice. The tails of monkeys are long. Sorry, tails. The tails of monkeys are long. कपीनां लाङ्गूलान् दीर्घं सन्ति. लाङ्गुलानि दीर्घानि सन्ति. लाङ्गुलानि. The next. Kalidas is first. कविषु कालिदासः प्रथमः. The man's servant goes to a village. नरस्य किङ्करः ग्रामं गच्छति और पुरुषस्य किङ्करः ग्रामं गच्छति. Kings reside in palaces. राजानः प्रासादेषु वसन्ति. राजानः अथवा नृपाः अथवा नृपतयः. Yes. Rich man dwells in mansions. Okay, here mansions is plural and rich man is singular. So one person can stay in different houses or different palaces. okay. Yeah. So धनिकः हर्मेषु वसन्ति. धनिकः हर्मेषु वसन्ति. धनिकः हर्मेषु वसति. Rama is the best of men. मनुष्येषु रामः श्रेष्ठः. The water of the lakes is salt. Lakes covered. In the previous sentence I wrote Ramaha Purushanam Shresthaha. Fine. Shashti or Saptami. To compare, we can use Shashti also, Saptami also. Manusha Ramah Shrestha. That is fine. Manusheshu Ramah Shrestha. That is also fine. Kasaranam Varihi Lavanam Asti. Vari iti vaktavya. Vari. Rasva ikaranta shabda. Neural gender. Varini, varini. There is snow on the tops of the mountains. गिरिशिखरे हिमः सन्ति. गिरिणां शिखरेषु हिमः अथवा हिमानि सन्ति. Yes. गिरिशिखरे is not the Samastapad, na? They are telling tops of the mountains, na? So okay. Girinam shikhare. You can say Girinam Shikareshu or Giri Shikareshu, that is Samastapada. No issues, grammatically it is correct only. Spills the wealth of Brahman. तेनः ब्राह्मणेषु धनं चोरयति. Of Brahmanas. Oh. So off will be Brahmanasya. Brahmanasya dhanam chorayati. Brahmanasya dhanam means Brahmanas used to have wealth even in ancient. I am pleased at the beauty of the gardens. Okay, this one I was not sure. I'll tell you what I wrote. Aham udyananam saundaryena prinayami. Swapritah asmi. Prasannah asmi. Who brings a leaf of the tree? सः वृक्षस्य पत्रम् आनयति. I throw ghee into the fire. Aham agnau ghrutam kshipami. Kshipam with Kshipati dhatu, see, there is a saptami.
The immunity of the sailors in the cause of the battle is the cause of battle. Sorry. नाविकानां वैरित्वात् युद्धस्य कारणं भवति. नाविकानां वैरं युद्धस्य कारणं भवति. वैरम. Okay. There is no medicine for a fool. मूर्खस्य अगदं नास्ति. मूर्खस्य अगदं नास्ति, मूर्खस्य औषधं नास्ति. By modesty, O Hari, are pleased. Are people pleased? Okay. हे हरे विनयेन जनाः प्रीणयन्ति. Which kind of sentence is it? By modesty, O Hari, are people pleased? So it would be, O Hari, people are pleased by modesty. People are people pleased. उनका शायद टाइपो है या ऐसा ही सेंटेंस होता है. If it is our people, then it should be a question mark, but this is a Sambodhan, right? O Hari. So it should be, O Hari, people are pleased by modesty. So by modesty, O Hari, people are pleased. As something. Anyway, here also we have to do unaware. What is this? Clouds moves in the sky. मेघाः आकाशे चरन्ति. The residence of ascetics is in forests. यतीनां निवासः वनेषु सन्ति. वनेषु भवति, निवासः भवति खलु. निवास सिंगुलर. यतीनां निवासः वनेषु अस्ति. निवास is the कर्तृपदम्. There are many jewels in the ocean. समुद्रे बहु रत्नाः सन्ति. रत्नाः पुल्लिंग नास्ति. रत्नं रत्नानि इति भवेत्. Flowers adorn the trees in the garden. उद्याने पुष्पाणि वृक्षान् भूषयन्ति. वृक्षान् भूषयन्ति. पुष्पाणि इति भवेत्. पुष्पाणि वृक्षान् भूषयन्ति. Man does not give room to anger in his mind. I didn't write it down, that sentence. Anyone else? बुधः चित्ते क्रोधम् अवकाशः न ददाति. क्रोधाय अवकाशं न ददाति. चतुर्थी कुर्मः. God, the sins of sinners. ईश्वरः पापीनां पापं क्षाम्यते. Papinam is also fine because papin word you are using. Or papa shabda they have used. So papanam papan, that is also fine. Lotuses grow in the water. Kamalani grow. Prarohanti. Rohan. Oh, Kamalani Jale. Jalani रोहन्ति. कमलानि जले रोहन्ति. अथवा वारिणि रोहन्ति. Yeah. So this we have finished. In next class we will learn next part. 10th part. You practice Atmanipada Kriya Padas along with sentences. So in next there will be avyayas as well as Vande Vandate Vandas, etc. Those dhatus. So we'll do that in next class.